ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम्। रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम्। उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यम् सनातनम्। येन सर्वानरेन् वत्स समरे विजयिष्यसि। आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपेन्नित्यम् अक्षय्यम् परमम् शिवम्। सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम्। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम्। पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम्। सर्वदेवात्मकोऽह्येषः तेजस्वी रश्मि भावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमोऽह्यपाम्पतिः। पितरो वसवः साध्याह्यश्विनौ मरुतो मनुः। वायुर्वह्निः प्रजा प्राणऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमाने। सुवर्णरजो भानुः हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्त सप्त्यम् मरीचिमाने। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमाने। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः। अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी हृग्यजुस्सामपारगः। घनवृष्टिरपाम् मित्रो विञ्जवीधी भ्रवङ्गमा। आतभीमण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमे गिरये नमः। ज्योतिर्गणानाम् पतये दिनाधिपतये नमः। जयाय जयभद्राय हरिदश्वाय ते नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय भीधाय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषाम् पतये नमः। तप्तजामीकराभाय वह्नये विश्वकर्मणे। नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नाशयत्येष वैभूतम् तथैव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम्। वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवम् जगत्पतिम्। एतत्त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणम् त्वम् वदिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमति। सर्वयत्नेन महता वधे तस्य धृतो भवति। अधरविरवदन् निरीक्ष्य रामम् मुदितमनाः परमम् प्रहृष्यमाणः। निशिचरपति संशयम् विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे आदित्यहृदयस्तोत्रम् नाम 170तमः सर्गः। सरथम् सारथिर्हृष्टः परसैन्यप्रदर्शनम् गन्धर्वनगराकारम् समुच्छ्रितपताकिनम्।